श्री शिवाय गुरवे नमः। श्रीशैलं शिखरावासं भ्रमराम्बापतिं शिवं मल्लिकार्जुननामानं सदाशिवमहं भजे। नानापापविशिष्टमूढमतयः कष्टं वहन्तः सदा मोक्षात् दूरतरा भवन्ति मनुजास्तेषां सुखावाप्तये। धर्मज्ञानामिह परसुखप्राप्तये प्रोक्तमेतत् वागीशेन प्रथितकविना सुप्रभातं पवित्रम्। देवादिदेव करुणाकर चन्द्रमौळे श्रीजाह्नवीगिरिसुतापहृतान्तरङ्ग श्रीशैलवास जगदीश्वर मल्लिनाथ उत्तिष्ठ रक्ष जगदुद्धरणैकशील। रात्रिर्गता मलिनतापहृता मतीनां सर्वेऽपि शम्भुभजनानुरताश्च भक्ताः त्वां प्रार्थयामि भज भक्तियुतैः सुगीतैः। निद्राविरामसमयः खलु मां क्षमस्व। नारायणः कमलया सह सम्भ्रमेण त्वद्दर्शनाय नतमस्तकबद्धपाणिः। ब्रह्मा च वेदचतुरः समुपस्थितो वै श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। वीरेश नन्दिवृषभेश्वर कार्तिकेयाः भृङ्गीश भैरव गणेश कुबेर मुख्याः तैलावलेपननिमित्तमिहागतास्ते श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। कर्पूरकेसरसुवासितवारिणा त्वां संस्नापयामहरमित्यमराङ्गनाश्च कुम्भाभिरञ्जितकराः समुपागता वै श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। ऐरावतोऽपि च मरीं परिगृह्य शुण्डे संबीजयामि गिरिजापतयेति भक्त्या। इत्यत्र तिष्ठति शिवालय बाह्यभागे श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। क्षीराभिषेकमधुना तव मस्तके हि कर्तुं प्रयत्नचतुरासुरकामधेनुः। क्षीरप्रपूरितकुचा समुपागताग्रे श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। हारैरनर्घ्यमणिराशिकृतैः प्रदीप्तैः केयूरकङ्कणकिरीटसुकुण्डलैश्च इन्द्रोऽपि भूषयितुमागतवान् भवन्तम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। गन्धर्वगायकनटा बहुवाद्ययुक्ताः रम्भादिभिः परिवृतास्तव नाट्यसेवां कर्तुं सुहासवदनाः समुपागतास्ते श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। सेवन्तिका बकुलचम्पकपुष्पमालाः अम्बाशिरोजनिचयेषु सुगन्धितेषु धर्तुं मुनीन्द्रवनितानि वः प्रपेदे श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। आनीतदेव निजवाहनवैरभावम् पश्यात्र सिंहवृषभोरगबर्हिणाद्याः आक्रोशयन्ति विकृतध्वनिभिर्विचित्रम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। नीलालका भगवती भ्रमराम्बिकादौ उत्थाय हर्षवदना स्मर वैरिणं त्वाम्
आलिङ्ग्यपादयुगले लुठतीव भाति श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। गङ्गा च शीतजलसेचन चित्तवृत्तिः संवीक्ष्य नग्नविकृतं तव देहरूपम्। लज्जावती नतमुखी खलु सा बभूव श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। श्रीरेणुकादिगुरवः शिवलिङ्गजाताः शैवीं सुभक्तिमतुलां निगमागमोक्ताम् संस्थाप्य दर्शनधियात्र समागतास्ते श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। अत्रैव पण्डितगुरुः शिवयोगनिष्ठः ब्राह्मी पवित्रसमये शिवमन्त्रपाठ शिष्यान् विबोधयति सार्थकशब्दजालैः श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। सानन्दकुम्भजदधीचि सनत्कुमाराः दूर्वासव्यासकपिलाद्यखिला मुनीन्द्राः अत्रागतास्तव स्वरूपसुदर्शनार्थम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। शैवाश्च वैष्णवजनावरवीरशैवाः जैनाश्च बुद्धमतिकाः समबुद्धिभावाः संसेवनार्थमिह पश्य समागतास्ते श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। कर्णाटकान्ध्रमहाराष्ट्रकलिङ्गबङ्गाः काश्मीरगुर्जरसुसिंहलद्राविडाद्याः त्वद्दर्शनार्थममितार्थयुताश्चरन्ति श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। रामश्च रावणवधागतपापशान्त्यै कुम्भोद्भवस्य कथनेन सहस्रलिङ्गम् संस्थाप्य पूजयितुमत्र समागतोऽस्ति श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। धर्मादयश्च विबुधाः खलु पाण्डुपुत्राः अज्ञातवासमनुभूय पुनः स्वराजम् प्राप्यागतास्तव सुभक्तिसमर्पणार्थम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। व्यासः पुराणपुरुषः खलु सूत्रकर्ता श्रीशैलखण्डरचनार्थमिहागतोऽस्ति सङ्ग्राहयन्ति विषयानपि तस्य शिष्याः श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। श्रीशैलपण्डितगुरोर्घनवैदिकत्वे पूजां समर्पयितुमर्चकवैदिकाद्याः अत्रागताः परिमलोदकपूर्णकुम्भैः श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। यात्रार्थिनः शिखरदर्शनलब्धपुण्याः तत्राटकेशमवलोक्य तथा गणेशम् श्रीवीरभद्रमभिवन्द्य समागता वै श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। गङ्गोदकेन परिपूरितकुम्भयुक्ताः आयान्ति रुद्रमभिषेचयितुं सुभक्ताः सोपानमार्गपतितास्तु शिवैकनिष्ठाः श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। शृङ्गारवीरकरुणाद्भुतहास्यमुख्यैः गीतैः स्तुवन्ति रसिकाः कविसार्वभौमाः आनन्दिताश्च कमलः प्रतिभासि मे त्वं
श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। वेदास्तुवन्ति स्मृतयः प्रतिपादयन्ति त्वामक्षरं शिवमनन्तमनेकरूपम्। शक्त्या विशिष्टमुभयात्मकमेकमाद्यम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। आजादिपण्डितगुरुर्वटदण्डधारी भस्मावलिप्ततनुरङ्गजभङ्गकारी भाष्यं विरच्य तव पादसमर्पणार्थम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। श्रीशङ्करादियतयः शिवपूजया वै जीवः शिवो भवति सत्यमिति स्तुवन्तः त्वध्यानमग्नमतयः समुपागताश्च श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। गोरक्षमुख्यमुरजः खलु तन्त्रसिद्धाः अग्नौ प्रविश्य शिवयोगसमाधिनिष्ठाः पश्येदमद्भुतमुमाधवयोगसिद्धाः श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। सर्वैः सुरैर्मुनिवरैः शिव एव पूज्यः इत्युन्नतध्वनिघनैर्मधुरैः सुगीतैः चन्द्रावती भजति शम्भुमुमापतिं त्वाम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। पाण्डित्यमण्डितजगद्गुरु श्रीपतिश्च भाष्यं विरच्य तव श्रीकरनामकं हि पादार्पणार्थमिह पश्य समागतोऽस्ति श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। कल्याणवासि शरणाः प्रभुदेव मुख्याः योगीश्वराः सुविदिते कदलीवनेऽस्मिन् कृत्वाधिवासमिह पश्य समागतास्ते श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। संसारदोषमवलोक्य दिगम्बरासा अक्काम्बिका मम पतिर्गिरिचन्नमल्लः इत्येकचित्तमवलम्ब्य समागता वै श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। सोल्लापुरे च तव जङ्गमरूपमैक्ष्य नैवेद्यमन्नकवलं भवदर्पणार्थम् धृत्वा गतोऽस्ति करुणां कुरु सिद्धरामे श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। पश्यात्र जङ्गमजगद्गुरुमल्लयोगी नन्नय्यचोडकविनारचितं सुकाव्यम् स्वीकृत्य बोधयति शम्भुमहत्त्वभागम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। श्रीसोमनाथ कविरद्य पुराणकर्ता आन्ध्रावनेः कविगुरुर्वरवीरशैवः त्वत्सन्निधौ नतशिराः कुरुते हि काव्यम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। सिद्धापुरे परमरेड्डि सती पवित्रा स्वस्रावमानितवती खलु मल्लमाम्बा अत्रागता तव पदार्चनमेव कर्तुम् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। प्रौढप्रतापयुत छत्रपतिः शिवाजी अम्बा प्रदत्त घनखड्ग विनष्ट शत्रुः त्वत्क्षेत्ररक्षणनिमित्तमिहागतोऽस्ति श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। तीर्थानि सन्ति शतशः शिखरे त्वदीये ऋष्याश्रमाश्च गुरुपञ्चमठाश्च शिष्याः त्वां रक्षकं बहुबलं शरणागतास्ते
श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। अत्रैव कुण्डमभिरञ्जति मल्लिकाख्यम् कुण्डम् मनोहरमघाघविनाशकम् च तत्तीर्थसेवनधिया मिलिताश्च भक्ताः श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। प्राचीनपण्डितगुरोर्घनपीठ एषः सम्राजते सततमीश निवासतुल्यः तत्त्वम् प्रबोधयति धर्मगुरुस्वशिष्यान् श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। एकत्र भेरिपटहध्वनिकर्कशत्वम् अन्यत्र वेणुमुरळीध्वनिमार्दवम् च उद्वेगहर्षयुगलम् सकृदातनोति श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। सिंहो गजश्च वृतसूकरपर्हिणाश्च व्याघ्रसृगालशचकृष्णमृगादयश्च स्वीयस्ववैरिह भवन्तमहो भजङ्गी श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। वन्यैर्वनस्पतिभिरुत्तमपुष्पगुच्छैः वृक्षैश्च पल्लवयुतैर्बहुवर्णरम्यैः त्वां भूषयत्विह गिरिर्वनदेवतात्मा श्रीमल्लिकार्जुन विभो तव सुप्रभातम्। नानायोगविशारदाश्च मुनयस्त्वत्पादसेवाशया कैङ्कर्यम् समुपेत्य दीनमनसा शैले चरन्ति स्वयम् राजानः सुखभोगभाग्यमतुलम् त्यक्त्वा विरक्ता इव त्वां सद्भक्तियुतास्तुवन्ति विविधम् शय्याम् विमुञ्च प्रभो। कुतो वा निद्राते सकलजनसंरक्षणवतः कुतः शय्या शम्भो त्रिभुवनविहारस्य भवतः तथाप्युक्तम् स्तोत्रम् तव चरणसन्दर्शनधिया यथा शीघ्रम् शिष्यम् परमकृपया पालय विभो। आनन्दितोऽसि गिरिजासहितः प्रसन्नः भक्तिप्रियोऽसि शिवशङ्करमल्लिनाथ धन्योऽस्मि दर्शनमभूत्तव पुण्यमूर्ते मां रक्ष रक्ष सकलानपि रक्ष शम्भो मां रक्ष रक्ष सकलानपि रक्ष शम्भो। इति श्रीशैलजगद्गुरु श्रीवागीश पंडिताराध्य भगवत्पाद विरचित श्रीपर्वत श्रीस्वयंभू श्रीलिंगचक्रवर्ती श्रीमन्मल्लिकार्जुन महास्वामी सुप्रभातम्।